सर्वेभ्यः नमस्कारः। बुद्धिकौमुदी कक्षां प्रति भवतां हार्दं स्वागतम्। पूर्वतनकक्षायां सुबन्ताः इत्यस्मिन् अध्याये कानिचन सुबन्तानि वयं दृष्टवन्तः। अस्यां कक्षायामपि तस्यैव अध्यायस्य अग्रिमान् शब्दान् वयं पश्यामः। शिक्षाशास्त्री इति शब्दः अस्माभिः पूर्वतनकक्षायां परामृष्टः। अस्यां कक्षायां तस्मात् शब्दात् वयम् अग्रे गच्छामः। शिवरामेण शिक्षाशास्त्री पठिता इति दोषयुक्तः प्रयोगः अस्माभिः क्रियते। शिक्षाशास्त्रं पठितम् इति कथनम् औचित्यम् आवहति। यथा स्थितं तु वाक्यम् आकुलितम् अस्ति। अत्र न हि शिक्षाशास्त्री इत्येषः शब्दः स्त्रियाम्, अतः पठिता इति प्रयोगः असाधुः। शिक्षाशास्त्री इति उपाधेः नाम अथवा उपाधिमतः नाम। एतच्च पदम् इन्नन्तम्, अतः शिक्षाशास्त्रिणम् इति द्वितीयान्तः प्रयोगः स्यात्। पठनविषयः न हि उपाधिः, पठ्यते हि शास्त्रम्, अतः शिक्षाशास्त्रं पठितम् इति प्रयोगः औचित्यम् आवहति। सः मम विषये निर्लक्ष्यतया व्यवहरति इति प्रयुज्यते। निर्लक्ष्यतया इति अस्थाने उपेक्षया इति प्रयोक्तव्यम्। अत्र कश्चन दोषः अस्ति। उपेक्षया इति भवितव्यम्। उपेक्षया इति प्रयोक्तव्यम्। निर्लक्ष्यशब्दः उपेक्षापर्यायः न। निर्गतं लक्ष्यं यस्मात् सः निर्लक्ष्यः तन्नाम लक्ष्यहीनः। तस्य भावः निर्लक्ष्यता। एतस्मिन् वाक्ये लक्ष्यहीनतायाः कापि प्रसक्तिः नास्ति। अत्र उद्दिष्टः अर्थः तु उपेक्षा इति, अतः उपेक्षया इति प्रयोगः एव साधुः। एवमेव निर्लक्षितवान् इति प्रयोगः अपि श्रूयते, दोषयुक्तः प्रयोगः। तत्रापि उपेक्षितवान् इति प्रयोक्तव्यम्। अद्य देशस्य प्रधानी भाषणं करिष्यति इति प्रायः प्रसिद्धः अयम् एतादृशः दोषयुक्तः प्रयोगः। मम ध्वनिः श्रूयते खलु? यदि न श्रूयते कृपया सूचयन्तु।
अद्य देशस्य प्रधानी भाषणं करिष्यति इति वाक्यम्। अयं दोषयुक्तः कश्चन प्रयोगः। प्रधानी इति अयुक्तम्। प्रधानमन्त्री इति प्रधानः इति वा प्रयोक्तव्यम्। प्रधानः नाम प्रमुखः मन्त्री प्रधानमन्त्री। मन्त्रिशब्दः यदि न इष्यते तर्हि प्रधानः इत्यस्यापि शब्दस्य प्रयोगः शक्यः। प्रधानी इति इन्नन्तं पदं न प्रयुक्तपूर्वम्। प्रधानः अस्य अस्ति इति प्रधानी इति अर्थः वर्णनीयः स्यात्। तदा तु प्रधानयुक्तः इति अर्थः सिद्ध्यते। तस्मिन् अर्थे तस्य पदस्य प्रयोगः नास्ति। अतः एतादृशस्य प्रयोगस्य परिहारः वरम्। अद्य देशस्य प्रधानमन्त्री भाषणं करिष्यति इति प्रयोक्तुं शक्नुमः। शत्रवः षड्यन्त्रं कुर्वन्तः सन्ति। अयमपि प्रायः प्रादेशिकभाषाप्रभावतः प्रयुज्यमानः शब्दः। षड्यन्त्रम् इति स्थाने कुतन्त्रम् इति प्रयोक्तव्यम्। षड्यन्त्रम् इति शब्दः एव न व्युत्पन्नः। षण्णां यन्त्राणां समाहारः इति विग्रहे उक्ते षड्यन्त्री इति रूपं स्यात्। तादृशः अर्थः तु अत्र न अभिप्रेतः। जयादिनिमित्तं वाममार्गेण यः उपायः चिन्त्यते सः अत्र निर्देष्टुम् इष्टः। तदर्थं कुतन्त्रशब्दः प्रयोक्तव्यः। कुत्सितं तन्त्रं कुतन्त्रम्। तन्त्रपदस्य उपायः व्यवहारः इत्यादयः अर्थाः सन्ति। पुस्तकस्य आवश्यकता नास्ति मम। आवश्यकता इति प्रयोगः न दोषाय। अवश्यं भावः आवश्यकं। भावे वै प्रत्ययः। आवश्यकशब्देनैव भावस्य उक्तत्वात् पुनः भावार्थे तल्प्रत्ययेन न अर्थः इति केचन वदन्ति। अत्र कश्चन दोषः अस्ति। आवश्य इति भवेत्। अतः आवश्यकताशब्दस्य असाधुत्वं ते मन्यन्ते। तेषां कथनस्य तात्पर्यं तु आवश्यकशब्दः मम ध्वनिः सर्वैः श्रूयते खलु? यदि
प्रायः अन्तर्जाले काचित् समस्या अस्ति इति भाति, अतः ध्वनेः मध्ये मध्ये न श्रूयते इति केचन वदन्तः सन्ति। प्रायः एषा अन्तर्जालस्य समस्या अस्ति। आवश्यकशब्दः धर्मीपरत्वेनापि बहुधा श्रूयते। यथा शेषाधिकारस्तावदावश्यकः इति तत्त्वबोधिनी व्याख्यायाम् शादीनां निवृत्त्यर्थमपि अधिकारः आवश्यकः, तृतीयासमासोऽपि आवश्यकः इति तत्त्वबोधिनी व्याख्यायां शेषे पूर्वसदृश इति सूत्रे च दृश्यते। अत्र स्थलत्रयेऽपि धर्मीपरत्वम् अत्यन्तं स्फुटमस्ति। धर्मीपरत्व अभावे समानविभक्तिकत्वं न स्यात्। आवश्यकत्व इति शब्दस्यापि प्रयोगः अस्ति। तस्येदम् इत्यादौ ग्रहणाभावाय तदावश्यकत्वात्, ग्रहणलाभाय तदावश्यकत्वात्, अतस्तेषु समासविधानस्य आवश्यकत्वात् इति विभाषा इति सूत्रे एतत् त्रयमपि बालमनोरमा व्याख्यायां वयं द्रष्टुं शक्नुमः। आवश्यकत्व इति शब्दः अत्र त्रिष्वपि वाक्येषु आवश्यकत्वप्रयोगः कृतः अस्ति। आवश्यकत्वशब्दः आवश्यकता इति पदं च समान अर्थकम्। आवश्यकत्वम् इति दोषयुक्तम् इति चिन्तयामः, तदा बालमनोरमा व्याख्याने प्रयुक्तमपि दोषयुक्तं स्यात्। अस्तु तथा न भवति। अतः आवश्यकता आवश्यकत्वम् इति द्वयमपि शुद्धमेव। उभयोः अपि साधुत्वप्रकारः एवं दर्शयितुं शक्यः। अवश्यं भावः आवश्यकं, भावे वुय् प्रत्ययः, आवश्यकम् अस्य अस्तीति आवश्यकः, अर्ष आदिभ्यो अच इति सूत्रेण मत्वर्थे अच, आवश्यकवान् इत्यर्थः फलितः भवति। तस्मात् शेषाधिकारः आवश्यकः इत्यादयः प्रयोगाः सिद्धाः। एवं व्युत्पादितात् आवश्यकशब्दात् त्वप्रत्यये आवश्यकत्वम् इति, तत्प्रत्यये आवश्यकता इति च सिद्धम्। अतः बालमनोरमा पङ्क्तिः अपि युक्ता एव। सः देशसेवायै स्वात्मानं समर्पितवान् अस्ति। स्वात्मानम् इति प्रयोगः अस्थाने, आत्मानम् इति प्रयोगः साधुः। आत्म स्वशब्दयोः समानः अर्थः। समानार्थकानि पदानि एकस्मिन्नेव वाक्ये न प्रयुज्यन्ते। तेषु अन्यतमः प्रयुज्यते। अतः अत्र स्वशब्दस्य परित्यागः करणीयः। आत्मानम् इति प्रयोगः करणीयः। आत्मशब्दं परित्यज्य स्वशब्दमात्रस्य अपि प्रयोगः कर्तुं शक्यः। स्वशब्दस्य आत्मीयः इत्यपि अर्थः अस्ति, तथापि आत्मनः स्वेति विशेषणम् अत्र औचित्यं न आवहति। तन्नाम स्वात्मानम् इति प्रयोगः अत्र न आवश्यकः, आत्मानम् इति प्रयोगः पर्याप्तः। अथवा स्वम् इति प्रयोगः कर्तुं शक्यते। सः देशसेवायै आत्मानं समर्पितवान् अस्ति, अथवा सः देशसेवायै स्वं समर्पितवान् अस्ति इति वक्तुं शक्यते।
बालेन पठनं लेखनम् इत्यादि कृतम्। इत्यादि इति प्रयोगः न असाधुः। इति आदिः यस्य तत् इत्यादि। विशेष्यपदस्य अनुपादानात् नपुंसकता। जातौ एकवचनम्। तस्मात् इत्यादि इति सिद्धम्। अथवा कार्यजातादिषु अन्यतमं पदम् अध्याह्रियताम्। तस्मादपि एकवचनत्वसिद्धिः। गृहं निर्मातव्यं, धनं सम्पादनीयम् इत्यादि आशाः मम न सन्ति। इत्यादयः आशाः इति इत्याद्याशाः इति वा प्रयोक्तव्यम्। इत्यादिशब्दः आशायाः विशेषणम्। आशाशब्दः बहुवचनान्तः अस्ति, अतः इत्यादिशब्दः अपि बहुवचनान्तः एव भवेत्। तस्मात् इत्यादयः आशाः इति प्रयोगः। यदि तयोः पदयोः समासः क्रियते तदा इत्याद्याशाः इति रूपम्। इत्यादि आशाः इत्यत्र विभक्तिः न योजिता, न वा समासः कृतः। अपदं न प्रयुञ्जीत नाम प्रातिपदिकमात्रं न प्रयोक्तव्यम् इति व्याकरण उक्तिः अस्ति। इत्यादि इति तु नपुंसके एव रूपम्। तस्य अन्वयः आशा इत्यत्र भवितुं न अर्हति। अतः इत्यादि इति नपुंसके इति उक्त्वा समर्थनं तु व्यर्थमेव। अतः गृहं निर्मातव्यं, धनं सम्पादनीयम् इत्यादयः आशाः मम न सन्ति इति वा इत्याद्याशाः मम न सन्ति इति वा प्रयोक्तव्यम्। अरण्ये विविधाः सस्यप्राणिपक्षिणः भवन्ति। प्राणिशब्दः अत्र अस्थाने, पशुशब्दः प्रयोक्तव्यः। प्राणी नाम प्राणवान्। प्राणाः तु मानवानां, पशूनां, पक्षिणाम्, अन्येषां जीविनां च भवन्ति। एवं प्राणवन्तः सर्वे अपि प्राणिनः एव भवन्ति। तस्मात् मानवाः अपि प्राणिनः एव। प्राणिषु अन्यतमाः पशवः। अरण्ये विविधाः इत्यस्मिन् वाक्ये पशवः एव निर्देष्टुम् इष्टाः। तस्मात् सस्यपशुपक्षिणः इति प्रयोक्तव्यम्। भाषाक्षेत्रे संस्कृतस्य महत्त्वं स्थानम् अस्ति। महत्त्वं स्थानम् इति असाधु। महत्त्वभूतं स्थानम् इति प्रयोगः उचितः। महत्त्वशब्दं विशेषणं कर्तुम् इच्छति वाक्यस्य प्रयोक्ता। विशेषणं धर्मिपरं चेदेव
विशेषेण समानविभक्तिकतया अन्वयं प्राप्नोति। महत्त्वम् इत्येतत् धर्मपरं, महतः भावः महत्त्वम्। एवं धर्मपरः शब्दः अन्येन स्थानशब्देन सह अन्वयं प्राप्तुं न अर्हति। अतः महत्त्वभूतः इति शब्दः प्रयोक्तव्यः। स च धर्मिपरः। सः विशेषणत्वेन अन्वयं प्राप्नोति। तस्मात् महत्त्वभूतं स्थानम् इति प्रयोगः साधु भवति। निरुद्योगः भारतस्य ज्वलन्तसमस्या अस्ति। ज्वलन्तसमस्या इति अपशब्दः, महती समस्या इति मार्गान्तरेण वा प्रयोगः करणीयः। ज्वलन्ती समस्या इति स्थिते पूर्वोत्तरपदयोः विभक्तिलोपे पुंवद्भावे समस्तपदात् पुनः सुबुत्पत्तौ ज्वलत्समस्या इति रूपम्। ज्वलन्तः इति तु पुंसि प्रथमा बहुवचनान्तं रूपम्। समासे तु विभक्त्यन्तानि रूपाणि पूर्वपदत्वेन न दृश्यन्ते अलुक्समासात् अन्यत्र। अतः पूर्वपदानां प्रातिपदिकरूपेण स्थितिः। ज्वलत्समस्या इति तु रूपं न भवति, इति रूपं भवति। न हि समस्या ज्वलति, सा हि अस्मान् ज्वालयति। या ज्वलति सा क्षीयते। क्षयार्थज्ञापकात् विशेषणात् समस्यायाः उग्रता न अनुभवगोचरतां याति। समस्यायाः उग्रता एव वक्त्रा ज्ञापयितुम् इष्टा। तस्मात् महती समस्या इति प्रयोगः परम्, अथवा भङ्ग्यन्तरेण प्रयोगः अपि भवितुम् अर्हति। पूजासमये अर्चकेन आरतिः कृता। आरतिः इति प्रयोगः अनुचितः। नीराजनम् इति प्रयोक्तव्यम्। आरतिपदस्य विश्रान्तिः, विरामः, निवृत्तिः इत्यादयः अर्थाः वर्णिताः कोशकारैः। नीराजनार्थः केनापि न वर्णितः। तस्मात् आरतिः इति प्रयोगः अस्थाने, नीराजनम् इति प्रयोगः उचितः। केचन आरतिशब्दस्य साम्यं चिन्तयन्तः आरार्तिकम्, आरात्रिकम् इत्यादीनि पदानि प्रयुञ्जते। तेषां साधुत्वकथनप्रकारः तु न ज्ञायते। अतः तेषां परिहारः एव वरम् इति भाति। देहलीनगरे मया गान्धिसमाधिः दृष्टा। गान्धिसमाधिः दृष्टा इति प्रयोगः अशुद्धः। गान्धिस्मारकं दृष्टम् इति प्रयोक्तव्यम्। प्रसिद्धस्य पुरुषस्य दिवङ्गतेः अनन्तरं तस्य स्मरणाय किञ्चन स्मारकं निर्मीयते।
प्रादेशिकभाषासु तस्य समाधिः इति नाम। संस्कृतभाषायां तत् स्मारकम् इति उच्यते। समाधिपदं योगशास्त्रीयं पारिभाषिकम् एकाग्रतया मनसः स्थापनरूपः ध्येयमात्रस्मरणरूपः ध्यानविशेषः समाधिः इति उच्यते। समाधिः अन्यः शवस्मारकम् अन्यत्, तयोः अभेदः नास्ति। अन्यदपि अत्र ज्ञातव्यं, समाधिशब्दः पुल्लिङ्गे अस्ति, अतः समाधिः दृष्टा इति प्रयोगः अनुचितः। समाधिः दृष्टः इति पुंसि प्रयोक्तव्यम्। शिष्येण गुरवे गुरुदक्षिणा दत्ता। गुरवे दक्षिणा दत्ता इति प्रयोगः उचितः। गुरवे या दक्षिणा दीयते सा गुरुदक्षिणा इति उच्यते। एतस्मिन् वाक्ये गुरुशब्दः द्विवारम् उपात्तः दृश्यते, तत् अनुचितम्। गुरवे दक्षिणा दत्ता इति आनुपूर्वी एव शोभते। एवमेव ग्रामस्य ग्रामाधिकारी, ग्रामस्य ग्रामदेवता, कार्यालयस्य कार्यालयप्रमुखः, गृहस्य गृहस्वामी, देवस्य देवालयः, ग्रन्थस्य ग्रन्थपरिचयः, राशेः राष्ट्रधिपतिः, राज्ञः राजकुमारः इति एते सर्वे प्रयोगाः अपि अनुचिताः। समानार्थकौ उभौ शब्दौ, एकः षष्ट्यन्तः परः समासाङ्गभूतः, समाने वाक्ये न प्रयोक्तव्यौ। एतस्मात् मम बहुखेदः अभवत्। गुरौ बहुश्रद्धा तस्य। अत्र वाक्यद्वये अपि बहुशब्दः प्रयुक्तः। आधिक्यार्थे सः अत्र प्रयुक्तः। बहुशब्दप्रयोगे न दोषः, किन्तु तत्र संस्कृतत्वं सौन्दर्यं वा न्यूनम्। एतादृशे अवसरे महच्छब्दः प्रयुज्यते संस्कृतक्षेत्रे। तस्मात् महान् खेदः, महती श्रद्धा इत्येवं प्रयोगः शोभते। महच्छब्दः अन्यासु भाषासु एतेन प्रकारेण न प्रयुज्यते। संस्कृते तु महान् तस्य प्रयोगप्रसरः। केचन प्रयोगाः यथा महत् दुःखं, महती निद्रा, महती वेदना, महान् आदरः, महान् कोपः, महान् आनन्दः, महान् सम्मर्दः, महत् आश्चर्यं, महती असूया,
महान् उत्कर्षः इत्यादयः। मम ह्यः मम मित्रम् आगतवान् आसीत्। मित्रम् आगतवान् इति वाक्यम् अशुद्धम्। मित्रम् आगतवत् इति वक्तव्यम्। मित्रशब्दः नपुंसके, आगतवान् इति तु पुंसि। आगतवत् शब्दस्य पुंस्त्वम् अत्र न सङ्गच्छते। मित्रशब्दस्य नपुंसकत्वात् आगतवत् शब्दस्य अपि नपुंसकता एव स्यात्। अतः मित्रम् आगतवत् इत्येव प्रयोक्तव्यम्। मम मित्रं रमेशः आगतवान् इति वाक्यप्रयोगः यदि भवति तन्नाम मध्ये रमेशपदस्य निवेशः यदि भवति तर्हि आगतवान् इति पुल्लिङ्गप्रयोगः सङ्गच्छते एव। मित्रशब्दः विशेषणं सत् गौणतां भजते। रमेशशब्दस्यैव प्राधान्यम्। तस्य पुंस्त्वात् आगतवत् शब्दस्यापि पुंस्त्वं युज्यते एव। यदि जनाः श्रद्धया कार्यं कुर्वन्ति चेत् देशस्य प्रगतिः सिद्ध्येत्। अत्र यदि इत्यस्य यः अर्थः स एव अर्थः चेत् इत्यस्यापि। अतः तयोः अन्यतरः प्रयोक्तव्यः। तन्नाम यदि शब्दः प्रयुक्तश्चेत् चेत् शब्दः परिहरणीयः। चेत् शब्दः प्रयुक्तश्चेत् यदि शब्दः परिहरणीयः। समानार्थकयोः सह प्रयोगः न युज्यते। शैत्यात् तस्य नासिकातः सिंहाणः स्रवति। पीनसात् इति प्रयोक्तव्यम्। शीतस्य भावः शैत्यम्। जलादिषु तत् दृश्यते। हेमन्तादिषु कुज्झटिकाहिमादिकारणतः परिसरे अपि शैत्यं दृश्यते। ज्वरादिषु प्रसङ्गेषु अपि शैत्यम् अनुभूयेत। पीनसः तु नासिकासम्बद्धः कश्चन रोगः। प्रतिश्यायः इति तस्य अपरं नाम। नासिकातः स्रावः पीनसकारणतः जायते, न तु शैत्यकारणतः। पीनसः तु शैत्यकाले यथा तथा औष्ण्यकाले अपि भवितुम् अर्हति। अतः शैत्यमन्यत् पीनसः अन्यः। अतः पीनसात् इति प्रयोक्तव्यम्। पीनसकारणतः निरन्तरं क्षुवः मम इति अपि बहुधा प्रयुज्यते। क्षुवः इति अपशब्दः। क्षवः इति क्षुतम् इति वा प्रयोक्तव्यम्। टु क्षु शब्दे क्षु इति धातुः भावे तप् प्रत्ययः क्षुतम् इति रूपम्। तस्यैव धातोः अप् प्रत्यये क्षवः इति रूपम्। उभयोः अपि समानः अर्थः। क्षुवः इत्यस्य साधुधातु नास्ति, अतः सः न प्रयोक्तव्यः।
सुभाषचन्द्रादीनां जन्मतः देशस्य घनता प्रवृद्धा। घनता इति प्रयोगः अस्थाने। गौरवम् इति प्रयोक्तव्यम्। घनशब्दस्य सान्द्रादयः अर्थाः सन्ति, किन्तु गौरवार्थकत्वं नास्ति तस्य। अतः पूर्वोक्ते वाक्ये घनता इति प्रयोगः अस्थाने। गौरवम् इति प्रयोगः औचित्यम् आवहति। मातुः वचने पुत्रः लक्ष्यं न ददाति। लक्ष्यम् इति पदम् अस्थाने। अवधानम् इति प्रयोक्तव्यम्। लक्ष्यपदस्य उद्दिष्टं, लक्षणेन युक्तम् इत्यादयः अर्थाः। उपर्युक्ते वाक्ये ते अर्थाः न अभिप्रेताः। अवधानम् इत्यर्थः अभिप्रेतः। अवधानं नाम मनसः एकाग्रता। अतः लक्ष्यम् अन्यत्, अवधानम् अन्यत्। तयोः पर्यायता कदापि नास्ति। अतः अवधानं न ददाति इत्येव अत्र वाक्ये वक्तव्यम्। केचन जनाः ध्येयविहीनं जीवनं यापयन्ति। अत्र ध्येयपदस्य स्थाने लक्ष्यपदस्य निवेशनं वरम्। यत् ध्यातुं योग्यम् अर्हं वा तत् भवति ध्येयम्। ध्यै चिन्तायाम् इति धातुः नाम चिन्तार्थकः ध्यै धातुः, तस्य यत् प्रत्ययः ध्येयम् इति रूपम्। यद्यपि यत् लक्ष्यं भवति तद् ध्येयमेव, तथापि लक्ष्यध्येययोः सूक्ष्मः कश्चन भेदः अस्ति। कश्चन अलसः बालः अस्ति इति चिन्त्यताम्। परीक्षायाम् उत्तीर्णताप्राप्तिः तस्य लक्ष्यम्, किन्तु सः सर्वदा क्रीडादिकं ध्यायति। एतादृशे प्रसङ्गे तस्य लक्ष्यम् अन्यत्, ध्येयम् अन्यत्। अतः तयोः अर्थभेदः भवत्येव। तथापि लक्ष्यं यस्य जीवने प्रमुखं तस्य जीवने ध्येयम् अपि तदेव भवति इत्यतः ध्येयलक्ष्ययोः क्वचित् पर्यायता अपि सम्भवति। स्मर्तव्यं यत् अत्र समानार्थकता क्वचिदेव इति। कफदोषादिकारणतः शरीरेऽपि कृमिः जायते। कृमिः इति रूपद्वयमपि साधु एव। पादविक्षेपार्थकस्य
क्रमुधातोः इति प्रत्ययः। क्रमि तमि शमि शति स्तम्भामत इच्च इति पाणिनीयं सूत्रम्। तेन सूत्रेण क्रमु इति धातोः इति प्रत्ययः क्रिमिः इति रूपम्। अस्मात् सूत्रात् सम्प्रसारणम् अनुवृत्तम् इत्यतः क्रिमिः इत्यपि रूपम्। अतः रूपद्वयमपि साधु एव। तथा हि कोशः कृमिर्न कृमिवत् कीटे लाक्षायां कृमिले खरे इति। श्रीधर महोदय, सन्देहः अस्ति वा? महोदय, शवः इत्युक्ते किम्? यः मृतः भवति तस्य शवः इति नाम। शवः पीनसकारणात् निरन्तरं क्षवः अन्यः, स्नीजिङ्ग् इति आङ्ग्लभाषया उच्यते। शवः इति सत्यं। पीनसकारणतः निरन्तरं शवः मम एवं। धन्यवादः। अद्य नाटके पात्रधारिणां वेषः उत्कृष्टः आसीत्। वेषः इति रूपद्वयमपि साधु एव। वेषः इत्यत्र विशल्र व्याप्तौ इति विशल्र इति धातोः घञ् प्रत्ययः। वेषः इत्यत्र विषप्रवेशने इति धातुः, नाम प्रवेशनार्थकः विषधातुः, तस्य धातोः घञ्। विशन्ति नयनानि अत्र धातुभेदात् रूपभेदः, किन्तु रूपद्वयमपि साधु एव। अहं सर्वविधेनापि भवतः साहाय्यं करिष्यामि। सर्वविधया इति प्रयोगः युक्ततरः। विधा नाम प्रकारः। प्रकारार्थकः विधाशब्दः स्त्रीलिङ्गः। कोशः अत्र उदाहृतः। विधा गजान्ने ऋद्धै च प्रकारे वेतने विधौ इति। पुंसि नपुंसके वा सः न उक्तः, अतः विधेन इति रूपं न सिद्ध्यति। विधाशब्दस्य तृतीयान्तं रूपं विधया इति। अतः सर्वविधया इति प्रयोगः समीचीनः। सर्वविधैरपि उपायैः कार्यस्य सिद्धिः चिन्तनीया। सर्वविधैः इति प्रयोगः न दोषाय। विधाशब्दः आकारान्तः इति अत्र पूर्वमुक्तम्। एवं स्थिते सर्वविधैः इति रूपं कथं सर्वविधाभिः इति खलु भवेत् इति प्रश्नः स्यात्। अत्र भ्रान्तिः मास्तु। सर्वविधशब्दः अकारान्तः,
सर्वविधैः इति तृतीया बहुवचनान्तं रूपम्। विधाशब्दः आकारान्तः इति सत्यम्। सर्वविधशब्दः अन्यः, सः अकारान्तः बहुव्रीहिसमासान्तः। सः उपायस्य विशेषणम्। उपायशब्दः पुल्लिङ्गे अस्ति, अतः तद्विशेषणभूतः सर्वविधशब्दोऽपि पुल्लिङ्गे एव प्रयुक्तः। एवमेव अनेकविधाः, बहुविधाः, नानाविधाः इत्यादयः अपि शब्दाः भवन्ति। साधु भवता समर्पकं कार्यं कृतम्। समर्पकम् इति प्रयोगः अस्थाने। समुचितम् इति योग्यम् इति वा प्रयोक्तव्यम्। समर्पणं यः करोति सः भवति समर्पकः। अत्र तादृशः अर्थः न अभिप्रेतः। कार्यस्य समुचितत्वं सुयोग्यत्वं वा प्रतिपादनीयम् अत्र अस्ति। तस्मात् तादृशः एव पदप्रयोगः चिन्तनीयः। केचन संस्कृतशब्दाः यस्य अर्थस्य वाचकाः भवन्ति तस्यैव अर्थस्य वाचकाः न भवन्ति, यथा ते प्रादेशिकभाषायां प्रयुज्यन्ते। अतः अस्मिन् विषये अस्माभिः अवधानं दातव्यम्। क्रुद्धेन तेन गाली दत्ता। अयमपि प्रादेशिकभाषाप्रभावकारणतः प्रयुज्यमानः शब्दः। गालिः इति प्रयोक्तव्यम्। स च शब्दः पुल्लिङ्गे, अतः गालिः दत्तः इति भवेत् आनुपूर्वी। गालिर्नाम शपनं निन्दा वा। गाल्यते विक्रियते श्रवणमात्रेण मनो यस्मात् येन वा। गल प्रस्रवणे। प्रस्रवणार्थकः गल धातुः। निच् इत् निजन्तः अयं शब्दः इति प्रत्ययः। गालिः शपनम् इति त्रिकाण्डकोशः। हिन्द्यादिभाषासु तस्य पदस्य ईकारान्तता स्त्रीत्वं च दृश्यते। संस्कृतभाषायां तु तस्य इकारान्तता पुंस्त्वं च कोशकारैः निर्दिष्टं दृश्यते। उद्याने जनाः आरामेण उपविशन्ति। अयमपि प्रादेशिकभाषाप्रभावयुक्तः प्रयोगः। आरामेण इति प्रयोगः अस्थाने। सुखेन इति ससुखम्
इति वा प्रयोक्तव्यम्। वाक्यप्रयोक्ता सुखोपवेशनम् इच्छति, किन्तु पदप्रयोगः तेन अन्यथा कृतः। आरामः नाम उद्यानम् उपवनं वा। सुखार्थकत्वं तस्य पदस्य नास्ति। हिन्द्यादिभाषासु तत् अस्ति, किन्तु संस्कृतभाषायां नास्ति। प्रादेशिकभाषाप्रभावतः अयं प्रयोगः क्रियते। अतः जनाः उद्याने ससुखम् उपविशन्ति, सुखेन उपविशन्ति इति वा प्रयोक्तव्यम्। कार्यक्रमान्ते कार्यकर्त्रा आभारप्रदर्शनं कृतम्। कृतज्ञता ज्ञापिता, धन्यवादाः समर्पिताः इत्यादीनि वाक्यानि अत्र प्रयोक्तव्यानि। आभारः इति पदम् अस्थाने। भारशब्दस्य यः अर्थः स एव भवितुमर्हति आभारशब्दस्यापि। स च अर्थः अत्र न अभिप्रेतः। सभाम् आगत्य जनैः शान्ततया उपविश्य यत् श्रुतं तदर्थं धन्यवादाः अर्पणीयाः, कृतज्ञता ज्ञापनीया। अतः तदनुगुणः एव वाक्यप्रयोगः चिन्तनीयः अत्र। भवता यत् उपकृतं तदर्थम् अहम् आभारी अस्मि। अयमपि प्रयोगः पूर्वतनवाक्यसदृशः एव। कृतज्ञः अस्मि इति प्रयोक्तव्यम्। वाक्यान्तरं वा चिन्तनीयम्। आभारशब्दस्य अर्थः पूर्वमुक्तः एव। वाक्यप्रयोक्त्रा कृतज्ञता ज्ञापयितुम् इष्टा। आभारशब्दस्य तादृशं सामर्थ्यं नास्ति, अतः स च परिहरणीयः एतादृशेषु स्थलेषु। लेखनस्य अन्ते लिख्यते साभारम् इति। कृतज्ञतापूर्वकं कस्माच्चित् मूलात् यदा विषयः उद्ध्रियते तदा प्रादेशिकभाषायाम् एतादृशः प्रयोगः क्रियते, किन्तु न एषा संस्कृतशैली। आभारशब्दः कृतज्ञतां न गमयति, अतः सकार्थज्ञम् उद्धृतम्, कृतज्ञतापूर्वकम् उद्धृतम् इत्यादयः प्रयोगाः प्रसङ्गेऽस्मिन् चिन्तनीयाः। एतावत्पर्यन्तं वयं सुबन्ताः इति अस्मिन् अध्याये कांश्चन शब्दान् दृष्टवन्तः। इतोपि द्वित्राः शब्दाः सन्ति। तदनन्तरम् अग्रिमं
अध्यायं वयं प्रविशामः। एतां कक्ष्याम् अत्र समापयामः। सर्वेभ्यः धन्यवादाः। शुभरात्रिः।